स्कंदपुराणोक्त श्री विष्णु सहस्रनाम स्तोत्रम्। श्री गणेशाय नमः। श्री लक्ष्मीनारायणाभ्यां नमः। देवा ऊचुः ब्रह्मन् केन प्रकारेण विष्णुभक्तिः परा भवेत् तत्सर्वं श्रोतुमिच्छामस्त्वत्तो ब्रह्मविदाम्बर। ब्रह्मोवाच श्रूयतां भोः सुरश्रेष्ठा विष्णुभक्तिमनुत्तमां। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। अभीप्सितार्थसिद्ध्यर्थं पूज्यते यः सुरैरपि। सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। कल्पादौ सृष्टिकामेन प्रेरितोऽहं च शौरिणा। न शक्तो वै प्रजाः कर्तुं विष्णुध्यानपरायणः। एतस्मिन्नन्तरे सद्यो मार्कण्डेयो महर्षिः। सर्वसिद्धेश्वरो दान्तो दीर्घायुर्विजितेन्द्रियः। मया दृष्टोऽथ गत्वा तं तदाहं समुपस्थितः। ततः प्रफुल्लनयनो सत्कृत्य चेतरेतरं पृच्छमानौ परं स्वास्थ्यं सुखासीनौ सुरोत्तमाः। तदा मया स पृष्टो वै मार्कण्डेयो महामुनिः। भगवन् केन प्रकारेण प्रजामेना मया भवेत् तत्सर्वं श्रोतुमिच्छामि भगवन्मुनिवन्दित। श्रीमार्कण्डेय उवाच विष्णुभक्तिः परा नित्या सर्वार्तिदुःखनाशिनी सर्वपापहरा पुण्या सर्वसुखप्रदायिनी। एषा ब्राह्मी महाविद्या न देया यस्य कस्यचित्। कृतघ्नाय ह्यशिष्याय नास्तिकाय नृताय च ईर्ष्यकाय च रूक्षाय कामिकाय कदाचन। तद्गतं सर्वं विघ्नन्ते यत्तद्धर्मं सनातनम्। एतद्गुह्यतमं शास्त्रं सर्वपापप्रणाशनं पवित्रं च पवित्राणां पावनानां च पावनं। विष्णोर्नाम सहस्रं च विष्णुभक्तिकरं शुभं सर्वसिद्धिकरं नृणां भुक्तिमुक्तिप्रदं शुभम्। अस्य श्री विष्णुसहस्रनाम स्तोत्रमन्त्रस्य मार्कण्डेय ऋषिः विष्णुर्देवताः अनुष्टुप्छन्दः सर्वकामानवाप्त्यर्थे जपे विनियोगः। अथ ध्यानं सजलजलदनीलं दर्शितोदारशीलं करतलधृतशैलं वेणुवाद्ये रसालं व्रजजनकुलपालं कामिनीकेलिलोलं तरुणतुलसीमालं नौमि गोपालबालम्। ॐ विश्वं विष्णुर्हृषीकेशः सर्वात्मा सर्वभावनः सर्वगः सर्वरीनाथो भूतग्रामाशयाशयः। अनादिनिधनो देवः सर्वज्ञः सर्वसम्भवः सर्वव्यापी जगद्धाता सर्वशक्तिधरो नघः। जगद्बीजं जगत्स्रष्टा जगदीशो जगत्पतिः जगद्गुरुर्जगन्नाथो जगद्धाता जगन्मयः। सर्वाकृतिधरः सर्वविश्वरूपी जनार्दनः। अजन्मा शाश्वतो नित्यो विश्वाधारो विभुप्रभुः ब्रह्मरूपैकरूपश्च सर्वरूपधरो हरः। कालाग्निप्रभवो वायुः प्रलयान्तकरोक्षयः महार्णवो महामेघो जलबुद्बुदसम्भवः। संस्कृतो विकृतो मत्स्यो महामत्स्यस्तिमिङ्गिलः। अनन्तो वासुकिः शेषो वराहो धरणीधरः। पयः क्षीरविवेकाढ्यो हंसो हैमगिरिस्थितः। हयग्रीवो विशालाक्षो हयकर्णो हयाकृतिः मन्थनो रत्नहारी च कूर्मो धरधराधरः। विनीन्द्रो निद्रितो नन्दी सुनन्दो नन्दनप्रियः। नाभिनालमृणाली च स्वयंभूश्चतुराननः। प्रजापतिपरो दक्षः सृष्टिकर्ता प्रजाकरः। मरीचिः कश्यपो दक्षः सुरासुरगुरुः कविः। वामनो वाममार्गी च वामकर्मा बृहद्वपुः। त्रैलोक्यक्रमणो दीपो बलयज्ञविनाशनः। यज्ञहर्ता यज्ञकर्ता यज्ञेशो यज्ञभुग्विभुः। सहस्रांशुर्भगो भानुर्विवस्वान् रविरंशुमान्। तिग्मतेजाश्चाल्पतेजाः कर्मसाक्षी मनुर्यमः। देवराजः सुरपतिर्दानवारिः शचीपतिः। अग्निर्वायुसखो वह्निर्वरुणो यादसाम्पतिः। नैऋतो नादनो नादी रक्षयक्षोधनाधिपः। कुबेरो वित्तवान् वेगो वसुपालो विलासकृत्। अमृतश्रवणः सोमः सोमपानकरः सुधीः।
सर्वौषधिकरः श्रीमान् निशाकरदिवाकरः विषारिर्विषहर्ता च विषकण्ठधरो गिरिः नीलकण्ठो वृषी रुद्रो भालचन्द्रो ह्युमापतिः शिवः शान्तो वशी वीरो ध्यानी मानी च मानदः कृमिकीटो मृगव्याधो मृगः मृगलाञ्छनः बटुको भैरवो बालः कपाली दण्डविग्रहः श्मशानवासी मांसाशी दुष्टनाशी वरान्तकृत् योगिनी त्रासको योगी ध्यानस्थो ध्यानवासनः सेनानीः सैन्यदः स्कन्दो महाकालो गणाधिपः आदिदेवो गणपतिर्विघ्नः विघ्ननाशनः रिद्धिसिद्धिप्रदो दन्ती भालचन्द्रो गजाननः नृसिंह उग्रदंष्ट्रश्च नखी दानवशानकृत् प्रह्लादपोषकर्ता च सर्वदैत्यजनेश्वरः शलाभः सागरः साक्षी कल्पद्रुमविकल्पकः हेमदो हेमभागी च हिमकर्ता हिमाचलः भूधरो भूमिदो मेरुः कैलासशिखिरो गिरिः लोकालोकान्तरो लोकी विलोकी भुवनेश्वरः दिक्पालो दिक्पतिर्दिव्यो दिव्यकायो जितेन्द्रियः विरूपो रूपवान् रागी नृत्यगीतविशारदः हा हा हूश्चित्ररथो देवर्षिर्नारदः सखा विश्वदेवाः साध्यदेवा धृताशीश्च चलोचलः कपिलो जल्पको वादी दत्तो हैहयसङ्घराट् वसिष्ठो वामदेवश्च सप्तर्षिप्रवरो भृगुः जामदग्न्यो महावीरः क्षत्रियान्तकरो ऋषिः हिरण्यकशिपुश्चैव हिरण्याक्षो हरप्रियः अगस्तिः पुलहो दक्षः पौलस्त्यो रावणो घटः देवारिस्तापसस्तापे विभीषणः हरिप्रियः तेजस्वी तेजदस्तेजी ईशो राजपतिः प्रभुः दाशरथी राघवो रामो रघुवंशविवर्धनः सीतापतिः पतिः श्रीमान् ब्रह्मण्यो भक्तवत्सलः सन्नद्धः कवची खङ्गी चीरवासा दिगम्बरः किरीटी कुडली चापि शङ्खचक्री गदाधरः कौसल्यानन्दनो दारो भूमिशायी गृहप्रियः सौमित्रो भरतो बालः शत्रुघ्नो भरताग्रजः लक्ष्मणः परवीरघ्नः स्त्रीसहायः कपीश्वरः हनुमान् नृक्षराजश्च सुग्रीवो वालिनाशनः दूतप्रियो दूतकारी ह्यङ्गदो गदताम्बरः वनध्वंसी वनीवेगो वानरध्वजलाङ्गुली रविदंष्ट्रीचलङ्काः हाहाकारो वरप्रदः भवसेतुर्महासेतुर्बद्धसेतुरमेश्वरः जानकीवल्लभः कामी किरीटी कुण्डली खगी पुण्डरीकविशालाक्षो महाबाहुर्घनाकृतिः चञ्चलश्चपलः कामी वामी वामाङ्गवत्सलः स्त्रीप्रियः स्त्रीपुरः स्त्रीणः स्त्रियो वामाङ्गवासकः जितवैरी जितकामो जितक्रोधो जितेन्द्रियः शान्तो दान्तो दयारामो ह्येकस्त्रीव्रतधारकः सात्विकः सत्त्वसंस्थानो मदः क्रोधः खरः बहुराक्षससंवीतः सर्वराक्षसनाशकृत् रावणारीरणक्षुद्रदशमस्तकच्छेदकः राज्यकारी यज्ञकारी दाता भोक्ता तपोधनः अयोध्याधिपतिः कान्तो वैकुण्ठो गुण्ठविग्रहः सत्यव्रतो व्रतीशूरस्तपि सत्यफलप्रदः सर्वसाक्षी सर्वगश्च सर्वप्राणहरो व्ययः प्राणश्चाथाप्यपानश्च व्यानोदानः समानकः नागः कृकलः कूर्मश्च देवदत्तो धनञ्जयः सर्वप्राणविदो व्यापी योगधारकधारकः तत्त्वविस्तत्त्वदस्तत्त्वे सर्वतत्त्वविशारदः ध्यानस्थो ध्यानशाली च मनस्वी योगवित्तमः ब्रह्मज्ञो ब्रह्मदो ब्रह्मज्ञाता च ब्रह्मसम्भवः अध्यात्मविद्विद्वो दीपो ज्योतिरूपो निरञ्जनः ज्ञानदो ज्ञानः ज्ञानी गुरुः शिष्योपदेशकः सुशिष्यः शिक्षितः शाली शिष्यशिक्षाविशारदः मन्त्रदो मन्त्रः मन्त्री तन्त्री तन्त्रजनप्रियः सन्मन्त्रो मन्त्रविन्मन्त्री यन्त्रमन्त्रैकभञ्जनः मारणो मोहनो मोही स्तम्भोच्चाटनकृत्खलः बहुमायो विमायश्च महामायाविमोहकः मोक्षदो बन्धको बन्दी ह्याकर्षणविकर्षणः ह्रीङ्कारो बीजरूपी च क्लीङ्कारः कीलकाधिपः सौङ्कारशक्तिमान् शक्तिः सर्वशक्तिधरोधरः अकारोकार ओङ्कारश्छन्दो गायत्रसम्भवः वेदो वेदविदो वेदी वेदाध्यायी सदाशिवः ऋग्यजुःसामाथर्वेशः सामगानकरोकरी त्रिपदो बहुपादी च शतपथः सर्वतोमुखः प्राकृतः संस्कृतो योगी गीतग्रन्थप्रहेलिकः सगुणो विगुणश्छन्दो निस्सङ्गो विगुणो गुणी निर्गुणो गुणवान् सङ्गी कर्मी धर्मी च कर्मदः निष्कर्मा कामकामी च निस्सङ्गः सङ्गवर्जितः
निर्लोभो निरहङ्कारी निष्किञ्चन जनप्रियः सर्वसङ्गकरो रागी सर्वत्यागी बहिश्चरः एकपादो द्विपादश्च बहुपादोऽल्पपादकः द्विपदस्त्रिपदोपादि विपादी पदसङ्ग्रहः खेचरो भूचरो भ्रामी भृङ्गकीटमधुप्रियः क्रतुः संवत्सरो मासो गणितार्को ह्यहर्निशः कृतं त्रेता कलिश्चैव द्वापरश्चतुराकृतिः दिवाकालकरः कालः कुलधर्मः सनातनः कलाकाष्ठा कलानाड्यो यामः पक्षः सितासितः युगो युगन्धरो योग्यो युगधर्मप्रवर्तकः कुलाचारः कुलकरः कुलदैवकरः कुली चतुराश्रमचारी च गृहस्थो ह्यतिथिप्रियः वनस्थो वनचारी च वानप्रस्थाश्रमो श्रमी वटुको ब्रह्मचारी च शिखासूत्री कमण्डली त्रिजटी ध्यानवान्ध्यानि बद्रिकाश्रमवासकृत् हेमाद्रिप्रभवो हैमो हेमराशिर्हिमाकरः महाप्रस्थानको विप्रो विरागी राघवान् गृही नरनारायणो नागो केदारोदारविग्रहः गङ्गाद्वारतपः सारस्तपो वनतपोनिधिः निधिरेष महापद्मः पद्माकरश्रियालयः पद्मनाभः परीतात्मा परिव्राट् पुरुषोत्तमः परानन्दः पुराणश्च सम्राट् राजविराजकः चक्रस्थश्चक्रपालस्थश्चक्रवर्तिनराधिपः आयुर्वेदविदो वैद्यो धन्वन्तरिश्च रोगः औषधीबीजसम्भूतो रोगी रोगविनाशकृत् अतीन्द्रियः सुखस्पर्शश्चर्मचारी विहङ्गमः गरुडः पक्षिराजश्च चाक्षुषो विनतात्मजः विष्णुयानविमानस्थो मनोमयतुरङ्गमः बहुवृष्टिकरो वर्षि ऐरावणविरावणः उच्चैः श्रवारुणोगामी हरिदश्वो हरिप्रियः प्रावृषो मेघमाली च गजरत्नपुरन्दरः वसुदो वसुधारश्च निद्रालुः पन्नगाशनः शेषशायी जलेशायी व्यासः सत्यवती सुतः वेदव्यासकरो वाङ्मी बहुशाखाविकल्पकः स्मृतिः पुराणधर्मार्थी परावरविचक्षणः सहस्रशीर्षा सहस्राक्षः सहस्रवदनोज्ज्वलः सहस्रबाहुः सहस्रांशुः सहस्रकिरणो नरः बहुशीर्षैकशीर्षश्च त्रिशिराविशिराः शिरी जटिलो भस्मरागी च दिव्याम्बरधरः शुचिः अणुरूपो बृहद्रूपो विरूपो विकराकृतिः समुद्रमाथको माथि सर्वरत्नहरो हरिः वज्रवैडूर्यको वज्री चिन्तामणिमहामणिः अनिर्मूल्यो महामूल्यो निर्मूल्यः सुरभिः सुखी पिता माता शिशुर्बन्धुर्धाता त्वष्टार्यमायमः अन्तःस्थो बाह्यकारी च बहिस्थो वै बहिश्चरः पावनः पावकः पाकी सर्वभक्षी हुताशनः भगवान् भगः भागी भवभञ्जो भयङ्करः कायस्थः कार्यकारी च कार्यकर्ता करप्रदः एकधर्मा द्विधर्मा च सुखी दूत्योपजीवकः बालकस्तारकस्त्राता कालो मूषकभक्षकः सञ्जीवनो जीवकर्ता सजीवो जीवसम्भवः षड्विंशको महाविष्णुः सर्वव्यापी महेश्वरः दिव्याङ्गदो मुक्तमाली श्रीवत्सो मकरध्वजः श्याममूर्तिर्घनश्यामः पीतवासाः सुभाननः चीरवासा विवासाश्च भूतदानववल्लभः अमृतोऽमृतभागी च मोहिनीरूपधारकः दिव्यदृष्टिः समदृष्टिर्देवदानववञ्चकः कबन्धः केतुकारी च स्वर्भानुश्चन्द्रतापनः ग्रहराजो ग्रहीग्राहः सर्वग्रहविमोचकः दानमानजपो होमः सानुकूलः शुभग्रहः विघ्नकर्तापहर्ता च विघ्ननाशो विनायकः अपकारोपकारी च सर्वसिद्धिफलप्रदः सेवकः सामदानी च भेदी दण्डी च मत्सरी दयावान् दानशीलश्च दानी यज्वा प्रतिगृही हविरग्निश्च रुस्थाली समिधश्चानिलो यमः होतोद्गाता शुचिः कुण्डः सामगो वैकृतिः सवः द्रव्यं पात्राणि सङ्कल्पो मुशलो ह्यरिणिः कुशः दीक्षितो मण्डपो वेदिर्यजमानः पशुः क्रतुः दक्षिणा स्वस्तिमान् स्वस्तिः याशीर्वादः शुभप्रदः आदिवृक्षो महावृक्षो देववृक्षो वनस्पतिः प्रयागो वेणुमान् वेणी न्यग्रोधश्चाक्षयो वटः सुतीर्थस्तीर्थकारी च तीर्थराजो व्रतीव्रतः वृत्तिदाता पृथुः पुत्रो दोग्धा गोर्वत्स एव च क्षीरं क्षीरवः क्षीरी क्षीरभागविभागवित् राज्यभागविदो भागी सर्वभागविकल्पकः वाहनो वाहको वेगी पादचारी तपश्चरः गोपनो गोपको गोपी गोपकन्याविहारकृत् वासुदेवो विशालाक्षः कृष्णगोपीजनप्रियः देवकीनन्दनो नन्दी नन्दगोपगृहाश्रमी यशोदानन्दनो दामी दामोदर उलूखली पूतनारिः पदाकारी लीलाशकटभञ्जकः
नवनीतप्रियो वाङ्मी वत्सपालकबालकः वत्सरूपधरो वत्सी वत्सहाधेनुकान्तकृत् बकारिर्वरवासी च वनक्रीडाविशारदः कृष्णवर्णाकृतिः कान्तो वेणुवेत्रविधारकः गोपमोक्षकरो मोक्षो यमुनापुलिनेचरः मायावत्सकरो मायी ब्रह्ममायापमोहकः आत्मसारविहारज्ञो गोपदारकदारकः गोचारी गोपतिर्गोपो गोवर्धनधरो बली इन्द्रद्युम्नो मखध्वंसी वृष्टः गोपरक्षकः सुरभित्राणकर्ता च दावपानकरः कली कालीयमर्दनः काली यमुना हृदविहारकः सङ्कर्षणो बलश्लाघ्यो बलदेवो हलायुधः लाङ्गलीमुसलीचक्री रामो रोहिणीनन्दनः यमुनाकर्षणोद्धारो नीलवासा हलोहली रेवतीरमणो लोलो बहुमानकरः परः धेनुकारिर्महावीरो गोपकन्याविदूषकः काममानहरः कामी गोपीवासोपतस्करः वेणुवादी च नादी च नृत्यगीतविशारदः गोपीमोहकरो गानी रासको रजनीचरः दिव्यमाली विमाली च वनमालाविभूषितः कैटभारिश्च कंसारिर्मधुहा मधुसूदनः चाणूरमर्दनो मल्लो मुष्टिमुष्टिकनाशकृत् मुरहामोदकामोदी मदग्नो नरकान्तकृत् विदाध्यायी भूमिशायी सुदामासु सखा सुखी सकलो विकलो वैद्यः कलितो वै कलानिधिः विशालाक्षी विशाली च पितृमातृविमोक्षकः रुक्मिणीरमणो रम्यः कालिन्दीपतिः शङ्खः पाञ्चजन्यो महापद्मो बहुनायकनायकः धुन्धुमारो निकुम्भग्नः शम्बरान्तो रतिप्रियः प्रद्युम्नश्चानिरुद्धश्च सात्वतां परितर्जुनः फाल्गुनश्च गुडाकेशः सव्यसाची धनञ्जयः किरीटी च धनुष्पाणिर्धनुर्वेदविशारदः शिखण्डी सात्यकिः शैब्यो भीमो भीमपराक्रमः पाञ्चालश्चाभिमन्युश्च सौभद्रो द्रौपदीपति युधिष्ठिरो धर्मराजः सत्यवादी शुचिव्रतः नकुलः सहदेवश्च कर्णो दुर्योधनो घृणी गाङ्गेयोऽथ गदापाणिर्भीष्मो भागीरथीसुतः प्रज्ञाचक्षुर्धृतराष्ट्रो भारद्वाजोऽथ गौतमः अश्वत्थामा विकर्णश्च जह्नुर्युद्धविशारदः सीमन्तिको गदीगाल्वो विश्वामित्रो दुरासदः दुर्वासा दुर्विनीतश्च मार्कण्डेयो महामुनिः लोमशो निर्मलो लोमी दीर्घायुश्च चिरोचिरी पुनर्जीवी मृतो भावी भूतो भव्यो भविष्यकः त्रिकालोऽथ त्रिलिङ्गश्च त्रिनेत्रस्त्रिपदीपतिः यादवो याज्ञवल्क्यश्च यदुवंशविवर्धनः शल्यक्रीडी विक्रीडश्च यादवान्तकरः कलिः सदयो हृदयोदायो दायदो दायभाग्दयी महोदधिर्मही पृष्ठो नीलपर्वतवासकृत् एकवर्णो विवर्णश्च सर्ववर्णबहिश्चरः यज्ञनिन्दी वेदनिन्दी वेदबाह्यो बलो बलिः बौद्धारिर्बाधको बाधो जगन्नाथो जगत्पतिः भक्तिर्भागवतो भागी विभक्तो भगवत्प्रियः त्रिग्रामोऽथ नवारण्यो गुह्योपनिषदासनः शालिग्रामः शिलायुक्तो विशालो गण्डकाश्रयः श्रुतदेवः श्रुतः श्रावी श्रुतबोधः श्रुतश्रवाः कल्किः कालकलः कल्को दुष्टम्लेच्छविनाशकृत् कुङ्कुमी धवलो धीरः क्षमाकरो वृषाकपिः किङ्करः किन्नरः कण्वः केकी किंपुरुषाधिपः एकरोमा विरोमा च बहुरोमा बृहत्कविः वज्रप्रहरणो वज्री वृत्रघ्नो वासवानुजः बहुतीर्थकरस्तीर्थः सर्वतीर्थजनेश्वरः व्यतिपातोपरागश्च दानवृद्धिकरः शुभः असङ्ख्येयो प्रमेयश्च सङ्ख्याकारो विसङ्ख्यकः मिहिकोत्तारकस्तारो भालचन्द्रः सुधाकरः किं वर्णः कीदृशः किञ्चित् किं स्वभावः किमाश्रयः निर्लोकश्च निराकारी ब्रह्वाकारैककारकः दौहित्रः पुत्रिकः पौत्रो नप्ता वंशधरोधरः द्रवीभूतो दयालुश्च सर्वसिद्धिप्रदो मणिः आधारोऽपि विधारश्च धरासूनुः सुमङ्गलः मङ्गलो मङ्गलाकारो माङ्गल्यः सर्वमङ्गलः नाम्नां सहस्रं नामेदं विष्णोरतुलतेजसः सर्वसिद्धिकरं काम्यं पुण्यं हरिहरात्मकं यः पठेत् प्रातरुत्थाय शुचिर्भूत्वा समाहितः यश्चेदं शृणुयान्नित्यं नरो निश्चलमानसः त्रिसन्ध्यं श्रद्धया युक्तः सर्वपापैः प्रमुच्यते नन्दते पुत्रपौत्रैश्च दारैर्भृत्यैश्च पूजितः
प्राप्नुते विपुलां लक्ष्मीमुच्यते सर्वसङ्कटात् सर्वान् कामान् वाप्नोति लभते विपुलं यशः विद्यावान् जायते विप्रः क्षत्रियो विजयी भवेत् वैश्यश्च धनलाभाढ्यः शूद्रः सुखमवाप्नुयात् रणे घोरे विवादे च व्यापारे पारतन्त्रिके विजयी जयमाप्नोति सर्वदा सर्वकर्मसु एकदा दशधा चैव शतधा च सहस्रधा पठते हि नरो नित्यं तथैव फलमश्नुते पुत्रार्थी प्राप्नुते पुत्रान् धनार्थी धनमव्ययं मोक्षार्थी प्राप्नुते मोक्षं धर्मार्थी धर्मसञ्चयं कन्यार्थी प्राप्नुते कन्यां दुर्लभां यत्सुरैरपि ज्ञानार्थी जायते ज्ञानी योगी योगेषु युज्यते महोत्पातेषु घोरेषु दुर्भिक्षे राजविग्रहे महामारी समुद्भूते दारिद्र्ये दुःखपीडिते अरण्ये प्रान्तरे वापि दावाग्निपरिवारिते सिंहव्याघ्राभिभूतेऽपि वने हस्तिसमाकुले राज्ञा क्रुद्धेन चाज्ञप्ते दस्युभिः सह सङ्गमे विद्युत्पातेषु घोरेषु स्मर्तव्यं हि सदा नरैः ग्रहपीडासु चोग्रासु वदबन्धगतावपि महार्णवे महानद्यां पोतस्थेषु न चापदः रोगग्रस्तो विवर्णश्च गतकेशनखत्वचः पठनाच्छवनाद्वापि दिव्यकाया भवन्ति ते तुलसीवनसंस्थाने सरोद्वीपे सुरालये बद्रिकाश्रमे शुभे देशे गङ्गाद्वारे तपोवने मधुवने प्रयागे च द्वारकायां समाहितः महाकालवने सिद्धे नियताः सर्वकामिकाः ये पठन्ति शतावर्तं भक्तिमन्तो जितेन्द्रियाः ते सिद्धा सिद्धिदा लोके विचरन्ति महीतले अन्योन्यभेदभेदानां मैत्रीकरणमुत्तमं मोहनं मोहनानां च पवित्रं पापनाशनं बालग्रहविनाशाय शान्तिकरणमुत्तमं दुर्वृत्तानां च पापानां बुद्धिनाशकरं परं पतद्गर्भा च वन्द्या च श्राविणी काकवन्ध्यका अनायासेन सततं पुत्रमेव प्रसूयते पयः पुष्कलदा गावो बहुधान्यफला कृषिः स्वामिधर्मपरा भृत्या नारी पतिव्रता भवेत् अकालमृत्युनाशाय तथा दुःस्वप्नदर्शने शान्तिकर्मणि सर्वत्र स्मर्तव्यं च सदा नरैः यः पठत्यन्वहं मर्त्यः स्वचिस्मान् विष्णुसन्निधौ एकाकी च जिताहारो जितक्रोधो जितेन्द्रियः गरुडारोहसम्पन्नः पीतवासाश्चतुर्भुजः वाञ्छितं प्राप्य लोकेऽस्मिन् विष्णुलोके स गच्छति एकतः सकला विद्या एकतः सकलं तपः एकतः सकलो धर्मो नाम विष्णोस्तथैकतः यो हि नाम सहस्रेण स्तोतुमिच्छति वै द्विजः सोऽयमेकेन श्लोकेन स्तुत एव न संशयः सहस्राक्षः सहस्रपात् सहस्रवदनोज्ज्वलः सहस्रनामानन्ताक्षः सहस्रबाहुर्नमोऽस्तु ते विष्णोर्नाम सहस्रं वै पुराणं वेदसम्मतं पठितव्यं सदा भक्तैः सर्वमङ्गलमङ्गलम् इति स्तवाभियुक्तानां देवानां तत्र वै द्विज प्रत्यक्षं प्राह भगवान् वरदो वरदार्चितः श्रीभगवानुवाच व्रियतां भोः सुराः सर्वैर्वरो स्मत्तोऽभिवाञ्छितः तत्सर्वं सम्प्रदास्यामि नात्र कार्या विचारणा इति श्रीस्कन्दमहापुराणे आवन्त्यखण्डे क्षेत्रमाहात्म्ये विष्णुसहस्रनामोऽध्यायः। श्रीविष्णवे नमः। विष्णवे नमः। विष्णवे नमः।